പ്രിയ പ്രേക്ഷകാः, ശ്രീമദ്വേദവ്യാസേന വിരചിതായാः ഭഗവദ്ഗീതായാः अर्जुनविषादयोगमिति प्रथम अध्यायात् समुद्धृताः 26, 27, 28तम श्लोकाः। तत्रावश्य स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्ठो विषीदन्निदमब्रवीत्। अथ पदच्छेदः। तत्र अवश्यद् स्थितान् पार्थः पितॄन् अथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीन् तथा श्वशुरान् सुहृदः च एव सेनयोः उभयोः अपि तान् समीक्ष्य सः कौन्तेयः सर्वान् बन्धून् अवस्थितान् कृपया परया आविष्टः विषीदन् इदम् अब्रवीत्। अथ अन्वयः। अथ पार्थः तत्र उभयोः सेनयोः अपि पितॄन् पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीन् तथा श्वशुरान् सुहृदः च एव अपश्यत्। अवस्थितान् तान् सर्वान् बन्धून् समीक्ष्य सः कौन्तेयः परया कृपया आविष्टः विषीदन् इदम् अब्रवीत्। अथ सारांशः। उभयोः सेनयोः मध्ये सन्निहितान् पितॄन् पितामहान् आचार्यान् मातुलान् भ्रातॄन् सुहृदः पुत्रपौत्रान् श्वशुरान् सखीन् च सः अर्जुनः अपश्यत्। अत्यधिकतया कृपया समेतः सविषादेन सह अर्जुनः कृष्णं प्रति युद्धम् अवदत्। धन्यवादः।